अस्य वर्षस्य संस्कृतसप्ताहाचरणम् अद्य आरभ्यते। सर्वेभ्यः संस्कृतसप्ताह शुभाशयाः। संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनुसमर्पणं। संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनुसमर्पणं। संस्कृतस्य सेवनं कार्यगौरवं स्मरन् विघ्नवारिधिं तरन् कार्यगौरवं स्मरन् विघ्नवारिधिं तरन् लक्ष्यसिद्धिमक्षिसा करोमि सोद्यमस्वयं यावदेति संस्कृतं प्रतिजनं गृहं गृहं यावदेति संस्कृतं प्रतिजनं गृहं गृहं तावदविरतागते तावदनुपदं पदं तावदविरतागते तावदनुपदं पदं। संस्कृतस्य सेवनं संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनुसमर्पणं। संस्कृतस्य सेवनं कामयेन सम्पदं भोगसाधनं सुखं कामयेन सम्पदं भोगसाधनं सुखं किञ्चिदन्यदाद्रिये विना न संस्कृतोन्नतिं गौरवास्पदं पदं नेतुमद्य संस्कृतं गौरवास्पदं पदं नेतुमद्य संस्कृतं बद्धकटिरयं जनो निधाय जीवनं पणं बद्धकटिरयं जनो निधाय जीवनं पणं। संस्कृतस्य सेवनं संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनुसमर्पणं। संस्कृतस्य सेवनं भाषिता च वागियं भाषिता भवेद् ध्रुवं भाषिता च वागियं भाषिता भवेद् ध्रुवं भाष्यमाणतां समेत्य राजतां पुनश्चिरं भरतभूमिभूषणं सर्ववाग्विभूषणं भरतभूमिभूषणं सर्ववाग्विभूषणं संस्कृतिप्रवाहकं संस्कृतं विराजतां संस्कृतिप्रवाहकं संस्कृतं विराजतां। संस्कृतस्य सेवनं संस्कृतस्य सेवनं संस्कृताय जीवनं लोकहितसमृद्धये भवतु तनुसमर्पणं। संस्कृतस्य सेवनं पुनरपि संस्कृतसप्ताहस्य शुभाशयाः।